ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः तृतीयोऽध्यायः। अथ उद्धव उवाच ततः सागत्य पुरं स्वपित्रोः चिकीर्षयाशं बलदेवसंयुतः निपात्य तुङ्गात् रिपुयूतनाथं हतं व्यकर्षद्व्यसुम्भोजसोर्व्याम् सान्धीपने सकृत्प्रोक्तं ब्रह्माधीत्य सविस्तरं तस्मै प्राधाद्वरं पुत्रं मृतं पञ्चजनोधरात् समाहुता भीष्मककन्यया ये श्रियः सवर्णेन बुभूष येषां गान्धर्ववृत्त्या मिषतां स्वभागं जग्रीपदं मूर्ध्नि ददत्सु पर्णः ककुद्मतो आविद्धनसोद्धमित्वा स्वयंवरे नाग्नजितिं वुवाह तद्भग्नमानानपि गृध्यतोऽज्ञान् जग्नीक्षतशस्त्रभृतस्वशस्त्रैः प्रियं प्रभुर्घ्राम्य इव प्रियाया विदित्सुरार्चद्द्युतरुं यदर्थे वज्र्याद्रवत्तं सगणोरुषान्दः क्रीडां मृगो नूनमयं वधूनां सुतं हृदेकं वपुषाग्रसन्तं दृष्ट्वा सुनाभोन्मथितं धरित्र्या आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तः पुरमाविवेश तत्राहृतास्ता नरदेवकन्याः कुजेन दृष्ट्वा हरिमार्तबन्धुम् उत्थाय सद्यो जगृहुः प्रहर्ष व्रीढानुरागप्रहितावलोकैः आसां मुहूर्त एकस्मिन् नानाघार्येषु योषितां सविदं जगृहे पाणीन् अनुरूपस्वमायया तास्वपत्न्यान् अजनयद् आत्मतुल्यानि सर्वतः एकैकस्यां दश दश प्रकृतेर्विबुभूषया कालमागधशाल्वाधीन् अनेकैरुन्दतः पुरम् अजीघनत्वयं दिव्यं स्वपुंसां तेजादिशते शम्बरं द्विविधं भानं मुरं बल्वलं एव च अन्यांश्च दन्तवक्त्रादीन् अवधीत् कांश्च घातयते अत ते भ्रातृपुत्राणां पक्षयोः पतितान् नृपान् चचालभूः कुरुक्षेत्रं येषामापततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हतश्रियायुषं सुयोधनं सानुचरं शयानं भग्नोर्मुर्व्यां नननन्द पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्द्रोण भीष्मार्जुन भीममूलैः अष्टादशाक्षौहिनिको मदंशैः आस्ते बलं दुर्विषहं यदूनां मितो यदेषां भविता विवादो मद्वामदाताम्रविलोचनानां नैषां वदोपाययियानतोऽन्यो मय्युध्यते अन्तर्दधते स्वयं स्म एवं सञ्चिन्त्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्म दर्शयन् उत्तरायां धृतः पुरोः वंशः साध्वभिमन्युना स वै द्रौण्यस्त्रसञ्चिन्नः पुनर्भगवता धृतः अयाजयद्धर्मसुतम् अश्वमेधैस्त्रिभिर्विभुः सोऽपि क्ष्मामनुजैरक्षन् रेमी कृष्णमनुव्रतः
भगवानपि विश्वात्मा लोकवेदपतानुगः कामांसि सेवेद्वार्वध्याम् असक्तः साङ्ख्यमास्थितः स्निग्धस्मितावलोकेन वाचा पीयूषकल्पया चरित्रेणानवध्येन श्रीनिकेतेन चात्मना इमं लोकम् अमुं चैव रमयन् सुतरां यधून् रेमे क्षणदया धत्त क्षणस्त्री क्षणसौहृदः तस्यैवं रममानस्य संवत्सरगणान् बहून् गृहं येधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनः स्वयं पुमान् को विस्रम्भेत योगेन योगेश्वरमनुव्रतः पुर्यां कदाचित् क्रीडद्भिः यतु भोजकुमारकैः कोपिता मुनयः शेपुः भगवन्मतकोविदाः ततः कतिपयैर्मासैः वृष्णिभोजान्दकादयः ययुः प्रभासं संहृष्टा रतैर्देव विमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषींश्चैव ततम्भसा तर्पयित्वात विभ्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांसि अजिनकम्भलान् यानं रतान् इभान् कन्या धरां वृत्तिकरीमपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणं गोविप्रार्तासवः शूराः प्रेणमुर्भुवि मूर्धभिः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुर उद्धव संवादे तृतीयोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।